హలో హాయ్ ఎవ్రీవన్ అండి మారుతీ సాహిత్య ఛానల్ ప్రేక్షకులకు స్వాగతం సుస్వాగతం అండి అంతా బాగున్నారా అండి మేమంతా బాగున్నామండి మనందరికీ వెంకటేశ్వర స్వామివారి ఆశీస్సులు వెళ్ళేవెళ్ళేలా ఉండాలని అమ్మవార్ల ఆశీస్సులు ఎల్లవేళలా ఉండాలని మనస్ఫూర్తిగా కోరుకుంటూ ఈరోజు మన మారుతీ సాహిత్య ఛానల్లో స్వామివారికి సంబంధించి శ్రీ గోవిందరాజస్తోత్రం విందామండి స్వామివారి ఆశీస్సులు మనందరికీ వెళ్ళేవెళ్ళేలా ఉండాలని మనస్ఫూర్తిగా మరోమారు కోరుకుంటూ శ్రీ గోవిందరాజ స్తోత్రం అండి శ్రీ వేంకటాచల విభో ईश्वरजयादिमदेवदेव नाथप्रसीदनतकल्पतरो नमस्ते लीलाविभूतिजनता परिरक्षणार्थम् दिव्यप्रभोदशुकयोगि स्वा समप्रभाव स्वामिन् भवत्पदसरोरुहसात्कृतं तं योगीश्वरं शठरिपुं कृपया प्रदे श्री दयाकर दिव्यमूर्ते। श्रीभूमिनायकदयाकरदिव्यमूर्ते देवा देवादिदेवादेव जगदेकशिरण्यमिष्णो गोपाङ्गणाकुचसरोरुहभृङ्गरा गोविंदराज विजयी भव कोमलावादिदेव फणिराज विहंगीटमणिराज विराजिता घ्रे राजाधिरा जुराजकुलाधी राजा राजा। गोविंद राज विजयी गोविंदराज विजयी भावा गो का सार योगी परमा अद्भुतभक्तिपद वाङ्माल्यभूषितमहोत्पल रम्यपादा गोपाविनाधव सुदेवकुमार गोविन्दराजविजयी भव

गोगोपजालपरिरक्षणबद्धदीक्षा गोपजालपरिरक्षणबद्धदीक्ष गोविन्दराजविजयी गोपवन्द्या मान्यानुभावमहदाह्वययो श्री शंखचक्रकमलाम गोपी चरित्र विचित्र विचिव गोविंदराज विजयी गोपना श्रीमत् पदपङ्कज भक्तिनिष्ठ श्रीभक्तिसारमुनिश्चितमुख्यतत्वा गोपीजनार्तिहर गोपजनान्तरङ्गा गोविन्दराजविजयै भव गोपरत्ना श्रीमत्पराङ्कुशमुनीन्द्रसहस्रगाधा संस्तूयमानचरणाम्बुज सर्वशेषिन् गोपालवंशतिलकाच्युतपद्मनाभा गोविन्दराजविजयी भव गोपवेशे महति पादपपक्षि पा जन्मा त्वद्भक् तः स्पृहया ता राज्ञा पुनः पुनरुपासितपादपद्मा गोविन्दराजविजयी भव गोरसज्ञा श्रीविष्णुचित्तकृतमङ्गलदिव व्यसुक्ते तन्मानसाम्बुरुहकल्पित नित्यवास गोपालबालयुवतीविडसार्वभौ मा गोविन्दराजविजयी भव गोवृषेन्द्रा श्रीविष्णुचित्तकुलनन्दनकल्पवल्ली गोपालकान्तविनिवेशितमाल्यलोल गोपाङ्गनाकुचकुलाचलमध्यसुप्ता गोविन्दराजविजयी भव गोधनाड्या भक्ताङ्गिरेणुमुनिना परमं तदीया शेषत्वमाश्रितवता विमलेन नित्यम् प्रबोधिकस्तुतिकृता ह्यवबोधितश्रीगोविन्दराजविजयी भवगोपबन्धो श्रीपाणिनामकमहामुनिगीयमान दिव्यानुभावदयमानधृगञ्चलाढ्या सर्वात्मरक्षणविचक्षणचक्रपाणे गोविन्दराजविजयी भव गोपिकेन्द्रा भक् तोत्तमाय परकालमुनीन्द्र नाम्ने विश्राणितातुलमहाधनमूलमन्त्रा पूर्णानुकम्पपुरुषोत्तमपुष्कराक्षोविन्दराजविजयी भव गोसनाथा सत्त्वोत्तरे चरमपर्वणि सक्तचित्ते शान्ते सदा मधुरपूर्वकवाङ्मुनेन्द्रे नाथप्रसन्न हृदयाम्बुजनन्दसूणो गोविन्दराजविजयी भव कुन्ददन्था भक्तप्रपन्नकुलनायकभाष्यकार सङ्कल्पकल्पतरु दिव्यफलमा फलामलात्मन् श्रीशेषशैलकटकाश्रितशेषयिन् गोविन्दराजविजयी विश्वमूर्ते देवप्रसीद सेनापतिप्रणिहिताखिलोकभारा श्रीवासदिव्यनगराधिपराजराजा गोविन्दराजविजयी भव वेदवेद्या श्रीमत्स्यठारि करुणाश्रितदेवगान ముని మునిసన్నుత పుణ్యకీర్తే గోబ్రాహ్మణ ప్రియగూరో శ్రీతిజా గోవిందరాజతమే ఇది శ్రీగోవిందరాజస్తోత్రం సంపన్నం శ్రీవేంకటేశ్వర పంచకస్తోత్రం విందామండి श्रीधरादिनायकं श्रीतापवर्गदायकं श्रीगिरीशमं बुजेक्षणं विचक्षणम् श्रीनिवासमादिदेवमक्षरं परात्परं नागराड्गिरीश्वरं नमामि वेङ्कटेश्वरम् उपेन्द्रमिन्दुशेखरविन्दजामरेन्द्रवृन्दारकादिसेव्यमानपादपङ्कजद्वयं चन्द्रसूर्यलोचनं महेन्द्रनीलसन्निभं नागराड्गिरीश्वरं नमामि वेङ्कटेश्वरम् नन्दगोपनन्दनं स नन्दनादिवन्दितं कुन्दकुट्मलाग्रदन्तमिन्दिरामनोहरम् नन्दकारविन्दशङ्कचक्रशाङ्गसाधनं नागराड्गिरीश्वरं नमामि वेङ्कटेश्वरम् नागराजपालनं भोगिनाथशायिनं नागवैरिगामिनं नगारिशेत्रुसूदनम् नागभूषणार्चितं सुदर्शनार्जुदायुधं नागराड्गिरीश्वरं नमामि वेङ्कटेश्वरम्

తారకాసుటవీ కుఠారమద్వితీయకం నాగరా నమామి వేంకటేశ్వరం ఇది శ్రీ వెంకటేశ్వర పంచక స్తోత్రం సంపన్నం స్వామివారి ఆశీస్సులు అమ్మవార్ల ఆశీస్సులు మనందరికీ ఎల్లవేళలా ఉండాలని మనస్ఫూర్తిగా కోరుకుంటూ ఈరోజు మన మారుతి సాహితీ ఛానల్లో మనం ఈ స్తోత్రాలు మీకు నచ్చినట్టయితే ఈ లైక్ చేయండి షేర్ చేయండి సబ్స్క్రైబ్ చేయండి మనందరం భగవంతుని వల్ల అందరం సుఖంగా సంతోషంగా ఆనందంగా ఆరోగ్యంగా ఉండాలని మనస్ఫూర్తిగా కోరుకుంటూ మీ మారుతీ సాహిత్య ఛానల్ అండి